श्री गुरुचरणारविन्दाभ्यां नमः। श्रीरामचन्द्र परब्रह्मणे नमः। इदानीं चिन्तनस्य विषयः अस्ति अभावः। जगति यावन्ति यावन्तः यावत्यः वर्तन्ते, जडं वा भवतु चेतनं वा भवतु, सर्वे अपि न्यायशास्त्रानुसारेण तर्कशास्त्रे सप्तपदार्थेषु अन्तर्भूताः सन्ति। अस्माकं तर्कशास्त्रे प्रथमपङ्क्तिरपि एवमेव अस्ति। द्रव्य गुण कर्म संयम विशेष समन्वय अभावः सप्तपदार्थाः। तत्र सप्त इति कथनमपि सप्तादन्य अतिरिक्तम् अन्यत् नास्ति इति वयं तत्र पठितवन्तः। तदा अत्र एकः जिज्ञासा वर्तते। यदि भावपदार्थ द्रव्य गुण कर्म सामान्य विशेष समन्वयः षट्कमपि भावपदार्थः। भावः सप्तमपदार्थरूपेण तत्र स्वीकृतः अस्ति। भावपदार्थः भावविषयः पदार्थः अस्ति चेत् समीचीनम्। अभावः इत्युक्ते यदि नास्ति तस्य पदार्थत्वं कथं शक्यते? नास्ति इति व्यवहारे वर्तमानः यदि किञ्चिदपि नास्ति चेत् तस्य पदार्थत्वं कथं शक्यते इति एका जिज्ञासा। अस्माकं व्यवहारे तु भूतले घटः नास्ति, जले पात्रं नास्ति, गृहे तण्डुलं नास्ति, वायोः रूपं नास्ति, आकाशे स्पर्शः नास्ति। एवमार्गेण व्यवहारे पश्यन्ते सन्ति। भूतले घटाभावः, घटस्य अभावः, घटः नास्ति, तदपि व्यवहारः। तदेव वायोः रूपं नास्ति, रूपाभावः। एवं तदा किमुच्यते? अभावः इति पदार्थः नास्ति इति वाक्यं सूच्यते। पदार्थः इत्युक्ते कः? अस्माकम् उच्चार्यमाणः, अस्माभिः उच्चार्यमाणः शब्दः पदः भवति। अक्षराणां समानः वा एकमक्षरमपि पदं भवितुमर्हति। तदस्ति सः शब्दः पदः, पदम् इत्युच्यते। अर्थवन्तः शब्दः तत् एकाक्षरं वा भवति, किमुच्यते? पदार्थः इत्युक्ते पदजन्य प्रतीतिविषयकत्वं तत्र। यदा जलम् आनय इज् आ इल् आ इल् अस्माकम् उच्चारितानि इच्छन्ति। जलम् आनय इति यदि वदामः, पुरतः व्यक्तिः जलपात्रम् आनय तदपेन कथं पदं न आनयति, पदस्य अर्थम् आनयति। सृष्टौ यदा सृष्टिं कृत्वा ईश्वरः एव स्वेच्छे ईश्वरेच्छया अस्मात् पदात् अयम् अर्थः बोद्धव्यः इति। अतः जलम् इत्युक्ते जलं पातुं योग्यः, उपयुक्तुं योग्यः, स्नातुं योग्यः, पाचनं कर्तुं योग्यः जलं जलम् इति व्यवहरति। इति पदस्य प्रतीतिजन्यविषयत्वं, पदजन्यप्रतीतिविषयत्वं, पदेन जन्यते प्रतीतिविषयत्वं। तदा वर्तते चेत् भूतले घटः नास्ति इति वदामः। किमपि व्यवहारमेव नास्ति इति वदामः। भूतले घटाभावः, अभावशब्देन घटः नास्ति, अत्र घटः नास्ति, बुद्धिः अत्र घटः नास्ति इति अर्थः प्रतीते एव खलु।
नास्ति शब्देन अभावशब्देन तत्र नास्ति इति घटः नास्ति इति अर्थः तृतीयः। अतः सः अभावः अपि पदार्थे स्वीकृतः अस्ति तर्कशास्त्रे। पदजन्यप्रतीतिविषयत्वं पदार्थस्य लक्ष्यम्। अभावपदश्रवणेन कस्यचित् विशेषपदार्थस्य तत्र नास्ति इति प्रतीतिविषयक ज्ञानम् अस्माकं लभ्यते। अभावः अपि पदार्थः। अभावे भेदप्रदर्शनम्। अभावः अस्माकं पठितुं तर्कसङ्ग्रहे अभावस्य चतुर्विधः प्रागभावः प्रत्ययसाभावः अत्यन्तभावः भागश्चैतन्यम् इति अस्ति। किन्तु न्यायसिद्धान्त किं वदति? अभावस्तु द्विधा संसर्गान्योन्यभावभेदतः प्रागभावस्तथाध्वंसोऽप्यत्यन्ताभाव एव च एवं त्रैविध्यम् आपन्नः संसर्गाभ्याम् विश्वनाथपञ्चाग्निः न्यायसिद्धान्तः विश्वनाथपञ्चाननस्य अभिप्रायः अभावः द्विविधः संसर्गाभावः अन्यत् अन्योन्यम् इति द्विधा भेदः अस्ति। तदा अस्माकं पठितं सः प्रागभावः प्रध्वंसाभावः अत्यन्ताभावः। प्रागभावः तथा ध्वंसः ध्वंसाभावः अत्यन्ताभावः एतत् त्रयमपि संसर्गाभावे इष्यते इत्युक्ते एवं त्रैविध्यमापन्नं संसर्गाभावः। संसर्गाभावः इत्युक्ते संसर्गाभावः द्विविधः भवति प्रागभावः प्रध्वंसाभावः अत्यन्ताभावः इति। अन्यत् एक अन्योन्याभावः। अन्योन्याभावे भेदः नास्ति इति विश्वनाथपञ्चाग्निः तत्र उक्तमस्ति। अस्माकं स्मृतमेव अस्ति प्रागभावः इत्युक्ते प्रागभावः तस्य उत्पत्तेः पूर्वं यः अभावः वर्तते प्रागभावः तद्भवति। प्रागभावः तद्भवति यदा घटस्य उत्पत्तिः भवति तत्पूर्वम् अनादितः यः अभावः वर्तते सः प्रागभावः। किन्तु यदा तस्य प्रतियोगी वर्तते आगच्छति प्रतियोगी इति यस्य अभावः सः प्रतियोगी भवति। यस्य अभावः अत्र वर्तते घटस्य तस्य प्रतियोगी कः भवति? घटः। घटः निर्मितः घटः अव्यक्तः अतः प्रागभावः निष्ठः। अनादितः वर्तमानः प्रागभावः प्रतियोगिनः सर्वे नश्यते सः प्रागभावः। प्रध्वंसाभावः किं भवति? यदा उत्पन्नः घटः कारणवशात् तस्य समुद्रपातेन वा अधःपातेन वा कथञ्चित् तदा नष्टः उत्पन्नः घटः। तस्य उत्पत्तिः अस्ति घटस्य। ध्वंसस्य उत्पत्तिः ध्वंस सः ध्वस्तः। प्रागभावे किं प्रतीतिः जायते? इदानीं घटः भविष्यति। अत्र घटः भविष्यति घटः नास्ति घटः भविष्यति इति प्रतीतिः जायते तत्र प्रागभावे। प्रध्वंसाभावे किं भवति? घटः ध्वस्तः उत्पन्नः घटः ध्वस्तः ध्वंसम् आगतः ध्वंसं गतः इति प्रतीतिः जायते। अतः ध्वंसः अनादिः वा चेत् तस्य जन्म अस्ति तस्य उत्पत्तिः अस्ति घटस्य किन्तु नाशः वर्तते खलु सः अनन्तः तस्य अन्तः नास्ति। पुनः स एव घटः कदापि न भवति। सहस्राणि घटानि भवन्ति निर्माणं कुर्वन्ति कुलालः घटान् करोति किन्तु ध्वस्तः घटः पुनः तस्य अन्तः तु
अनन्तः अतः प्रध्वंसाभावः अनन्तः रागभावः अनादिः शान्तः अन्तः अस्ति यदा प्रतियोगी आगच्छति तदा सः नश्यति प्रथमः अनादिः च शान्तः प्रध्वंसभावः केवलम् अनादिः नास्ति तस्य सादिः आदिः अस्ति किन्तु अन्तः नास्ति अतः आनन्दः इति उच्यते अन्योन्याभावः तु नास्ति इति प्रतीतिजनकः एवमेव घटः नास्ति इत्युच्यते चेत् अत्यन्ताभेदः ते एते त्रयः अपि संसर्गाभावः इत्युच्यते इति सनातनपञ्चमैः उक्तम् अन्यत् तु अन्योन्यभावे नास्ति इति प्रतीतिजनकः कः भवति अत्यन्ताभेदः घटः भविष्यति इति प्रतीतिजनकः भवति घटः ध्वस्तः इति प्रतीतिजनकः भवति प्रध्वंसः भवति घटः नास्ति इति प्रतीतिजनकः भवति अत्यन्ताभेदः घटो न पटः घटभेदवान् पटः इति प्रतीतिजनकः भवति अन्योन्याभावः अभावः इत्युक्ते किं भावभिन्नत्वं तदा भावः नास्ति तस्य भावभिन्नत्वम् अभावत्वं भवति संसर्ग अभावत्वम् इत्युक्ते किम् अन्योन्य अभावभिन्न अभावः अन्योन्य अभावेन भिन्नं भवति अतः एव खलु अन्योन्यः अन्यत् लिखितमस्ति संसर्गाभावः त्रिधा वर्तते इति त्रैविध्यम् आपन्नः अन्योन्याभावः एकः एव अतः अन्योन्याभावः अन्यः एतत् त्रयमपि संसर्गाभावः अन्यत् अतः एव संसर्गाभावत्वं किं भवति अन्योन्य अभावत्व भिन्न अभावत्वम् इति संसर्गाभावः अन्योन्याभावत्वं किं भवति अन्योन्याभावत्वं तादात्म्यसम्बन्धावच्छिन्नः भवति अन्योन्याभावत्वं किं भवति तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताः अभावः तस्य आत्मा तदात्मा तदात्मस्य भावः तादात्म्यः तदा घटः न घटः इत्युच्यते चेत् घटः तादात्म्यसम्बन्धेन घटे वर्तते तस्य अभावः तत्र वर्तते पटे घटस्य अभावः वर्तते तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताः अभावः सः भवति अन्योन्य अभावः तादात्म्यसम्बन्धेन घटः स्वस्मिन्नेव वर्तते खलु अन्यत्र वर्तते वा इति चेत् न अतः तादात्म्यसम्बन्धेन घटाभावः अन्योन्यभावः स च अन्योन्याभावः स च प्रतियोगितावच्छेदभूत घटत्वादिमत् घटत्वं तद्घटत्वं विहाय सर्वत्र प्रतियोगिता घटे एव वर्तते तत्र प्रतियोगिता कुत्र वर्तते तेन अवच्छेदीभूत घटत्वादिमत् यत्र वर्तते तत् घटं विहाय प्रपञ्चे सर्वत्र तस्य अभावः वर्तते अन्योन्याभावः यस्य अभावः सः कस्य प्रतियोगी भवति इति अस्माभिः दृष्टिर्भवति घटस्य अभावः घटः प्रतियोगी भवति तन्निष्ठप्रतियोगिता धर्मसम्बन्धाभ्याम् अवच्छिन्ना धर्मेण वा अवच्छिन्ना भवति सम्बन्धेन वा अवच्छिन्ना भवति द्वाभ्यामपि अवच्छिन्ना किन्तु प्रागभाव प्रध्वंसाभावयोः प्रतियोगिता सम्बन्धावच्छिन्नता वर्तते अर्थात् अत्यन्ताभावे एव यत् प्रागभावे वा प्रध्वंसाभावे वा प्रतियोगिता सम्बन्धावच्छिन्नता वर्तते अभावबुद्धौ प्रतियोगी येन प्रकारेण भासते अभावे प्रतियोगी येन प्रकारेण भासते सः प्रकारीभूतः धर्मः प्रतियोगितायाः अवच्छेदकः येन च सम्बन्धेन प्रतियोगी निषिध्यते तत् भवति प्रतियोगिता अवच्छेदकः सम्बन्धः भवति घटो न पटः इति वदामः चेत्
घटः तादात्म्येन पटः भवति वा? न भवति इति घटे तादात्म्येन पटस्य निषेधः। घटे तादात्म्यसम्बन्धेन घटः घटे एव वर्तते, पटे न वर्तते। तादात्म्यसम्बन्धेन घटे पटनिषेधः। अन्योन्ये भावीय प्रतियोगिता तादात्म्यसम्बन्धावचनं प्रागभावत्वम् इति अस्माभिः दृष्टम्। अस्माभिः अनादिः सामतः एतत् तर्कसङ्ग्रहे पठितमस्ति। किन्तु विश्वनाथपञ्चाङ्गः किं वदति? विनाश्य भावत्वं प्रागभावत्वं। विनाशि विनाशि इत्युक्ते भावत्वम् अस्ति, विनाशि अभावत्वम्। अभावत्वं नश्यति। प्रतियोगिता यदा प्रतियोगी भवति तत्र उत्पद्यते तदा विनश्यति। तादृशः अभावत्वं विनाशे अभावत्वं प्रागभावत्वम्। किमर्थम् एवम् उक्तम्? अभावत्वमेव प्रागभावत्वम् इति वदामः खलु। इति उक्तं चेत् अभावत्वम् इत्युक्ते घटादौ सर्वत्रापि अतिव्याप्तिः भवितुमर्हति, अभावत्वं सर्वत्र भवितुमर्हति। अत एव किमुक्ते अभावत्वं केवलं न उक्तं, विनाशि अभावत्वम् इति। विनाशि अभावत्वं प्रागभावत्वं ध्वंसे अतिव्याप्तिवारणाय ध्वंसं भवति खलु। ध्वंसे तु अतिव्याप्तिवारणाय यदापि तत्र वर्तते चेत् तद्ध्वंसः स्वयं स्वेन भवति इति तद्ध्वंसः भवति एव। ध्वंसे अतिव्याप्तिवारणाय विनाशित्वम् इति विशेषः। घटादौ अतिव्याप्तिवारणाय तत्र किं पदम् अस्ति? घटादौ अतिव्याप्तिवारणाय अभावत्वम्। प्रध्वंसाभावः तत्र किम् उच्यते? विश्वनाथपञ्चाङ्गे जन्याभावत्वं ध्वंसत्वम्। जन्य जनतं नास्ति। घटः वा पटः वा किमपि जनतं नास्ति, उत्पत्तिः आसीत्, तदनन्तरं जन्य अभावत्, तदनन्तरं यः अभावत्वं ध्वंसाभावत्वं तत् प्रध्वंसाभावः। प्रागभावे अतिव्याप्तिवारणाय जन्यत्वविशेषः। यदि जन्यत्वं न वदामः, अभावत्वं वदामः प्रागभावे अन्याभावे अपि तत्र अतिव्याप्तिः भवितुम् अर्हति। अतः जन्य अभावत्वं घटादौ अतिव्याप्तिवारणाय अभावविशेषः। यदि अभावत्वं न वदामः, जन्यम् इति वदामः, घटः जन्यपदार्थः एव खलु, प्रागभावे अपि तदेव। घटादौ अतिव्याप्तिवारणाय एव तत्र एवं तत्र विनाशी अभावत्वम्, अत्र जन्य अभावः। जन्यत्वं किमर्थम् उक्तं? घटादौ अतिव्याप्तिवारणाय। घटः ग्रस्तः इति प्रतिपदम्। अत्यन्तभावः किं भवति? अत्र संसर्गाभावेन तत्र त्रैविध्यम् आपन्नः इति उक्तः। अतः अत्र लक्ष्यं किमस्ति? नित्यसंसर्गाभावत्वम् अत्यन्ताभावः। नित्यत्वे सति पुरा अस्माभिः उक्तं नित्यत्वे सति अभावत्वम् इत्युक्तं खलु, अत्यन्ताभावत्वम्। इदानीं नित्यसंसर्गाभावत्वम् अत्यन्ताभावत्वम्। नित्यत्वं किं भवति? प्रागभावप्रतियोगित्वे सति ध्वंस अप्रतियोगित्वं भवति नित्यत्वम्। अत्यन्ताभावः भवति इत्युक्ते नित्यसंसर्गाभावत्वे सति अत्यन्ता नित्यत्वे सति संसर्गाभावत्वे सति अभावत्वं संसर्ग तदा अत्यन्ताभावत्वम्। अत्यन्ताभावत्वं यदि नित्यः यदि नित्यः भवति अत्यन्ताभावः, यदि घटः आनीतः भूतले न्यस्तः, घट आनयन अनन्तरमपि तदा घटवति भूतलं भवति। यदा घटः भूतले निवेशयामः घटवति भूतलं, तत्र घटः नास्ति इति प्रतीतिः स्यात्। अत्यन्ताभावः यदि नित्यः भवति, घटः नास्ति, अभावः तत्र वर्तते खलु।
घटानात् पूर्वं तत्र घटः वर्तते खलु। यदि वा घटः अपसारितः तत्रापि घटाभावः वर्तते खलु। पुनः घटः आनीतः तत्र घटोद्भूते तद् भावः वर्तते खलु। अतः घटो नास्ति प्रकृतिः आपत्तिः कथम्। अतः मुक्तावलीकारः किं वदति, यत्र तु भूतलादौ घटादिकम् अपसारितं पुनः च तत्र घटकालस्य सम्बन्ध अघटकत्वात् अत्यन्ताभावस्य नित्यत्वेऽपि घटकाले न घट अत्यन्ताभावबुद्धिः भवति। अत्यन्ताभावः नित्यः एव, तत्र न सन्देहः। किन्तु अत्र घटः आनीतः अपसारितं पुनः आनीतम् एतत्तु तत्र घटकालस्य यदा घटम् अस्ति, यदा वयं चिन्तयामः हस्ते पुस्तकम् अस्ति, हस्ते पुस्तकम् अस्ति, तत्र सम्बन्धः अस्ति, हस्तपुस्तकमध्ये सम्बन्धः अस्ति। यदि पुस्तकम् अपसारितं चेत् तत्र पुस्तकमपि अस्ति, हस्तमपि अस्ति, सम्बन्धिनः सन्ति, सम्बन्धिनौ स्तः। पुस्तकमध्ये यतः सम्बन्धी हस्तः अस्ति, किन्तु द्वयोर्मध्ये सम्बन्धः वर्तते न वर्तते। अतः अत्र सम्बन्ध अघटकत्वात्, यदि घटः नास्ति सम्बन्ध अघटकत्वात् घटाभावबुद्धिः वर्तते। यदि घटः आनीतः यदा प्रतियोगी तत्र वर्तते चेत् स्वरूपसम्बन्धः नश्यति, अभावे वर्तमानः स्वरूपसम्बन्धः तत्र नश्यति सम्बन्ध अघटकत्वात्। तदा तु घटः अस्ति संयोगसम्बन्धः, अतः घटस्य प्रतीतिः भवति। घटाभावस्य नित्यत्वेऽपि भूतले तत्सम्बन्धाभावात् भूतलवृत्ति घटसंयोगकालस्य अत्यन्ताभावप्रतीतो न घटत्व घटाभावबुद्धिः। अतः घटत्वं मानीतं चेत् तत्र यदा प्रतियोगिनः प्रवेशः भवति तत्रस्थः स्वरूपसम्बन्धः अभावस्थः स्वरूपसम्बन्धः नश्यते, सम्बन्धनाशे सति संयोगसम्बन्धः वर्तते इति कारणात् अस्माकं घटवत् भूतलम् इति प्रतीतिः तदेव न यत्र कालत्रयेवपि प्रतियोगी नश्यते। अभावत्वं कालत्रयेवपि वर्तमानम्, अभावत्वं नित्यम् इति कथं वक्तव्यं। केचित् वदन्ति प्रागभावः अपि नित्यः प्रध्वंसाभावः अपि नित्यः, किन्तु नित्यः भवति अनादिः भवतु, एकः अनादिः अन्यः अनन्तः भवतु, किन्तु द्वयोरपि उत्पत्तिः वा नाशः वा अस्ति। यदि उत्पत्तिर्वा नास्ति नाशः वा नास्ति तदेव व्यवहारः। तत्र प्रागभावे तु अनादिः, किन्तु प्रतियोगिनः उत्पत्तिसमये नश्यति, तदेव प्रध्वंसाभावस्य अनन्तः, किन्तु उत्पत्तिः अस्ति साधिः। अतः द्वयोः नित्यसम्बन्धः नास्ति, केवलम् अत्यन्ताभावस्यैव नित्यसम्बन्धः वर्तते। कालत्रयेऽपि प्रतियोगी भवति चेत् तत्र अत्यन्ताभावः, तत्र कालत्रयेऽपि इति न करोति, कदाचिदपि तत्र घटः अस्ति भवति, तत्र कदाचित् घटयतेः सत्त्वात् अत्यन्ताभावः इति न शक्यते इति वादः अस्ति। न्यायैकदेशिनः, न्यायशास्त्रस्य एकदेशिनः किं वदन्ति, नित्यप्रतियोगिका अभावः भवति अत्यन्ताभावः, नित्य अन्यप्रतियोगिका अभावः सामयिकाभावः इति अस्ति। यस्मिन् समये घटः वर्तते तदा घटप्रतीतिः, यस्मिन् समये घटः नास्ति इति सामयिक अभावः अपि चतुर्थः अङ्गीकरणीयः इति उक्तमस्ति। चतुर्थः अभावः इत्युक्ते अभावः कथं चतुर्थः इत्युक्ते संसर्गाभावत्वविषये एव उच्यते। प्रागभावः, विध्वंसाभावः, अत्यन्ताभावः, चतुर्थः अभावः भवति सामयिक अभावः, अन्योन्याभावः।
चतुर्थः अभावः अपि स्वीकरणीयः इति न्याये एकदेशवादिनः वर्तन्ते। किन्तु मुक्तावलीकारेण किमुक्तं तद्विषये एव उक्तं तत्र उत्पादविनाशशाली चतुर्दोऽयम् अभावः इति केचित् इति उत्पादविनाशशाली तदेव सम्बन्धविषये अस्माकम् उक्तं खलु तत्तत् कालोचितं तत्तत् काल तत्तदधिकरणसमये तदैव तत्र उत्पादविनाशशाली चतुर्दोऽयम् अभावः यत्र न भवति उत्पादः विनाशाली घटस्य तत्र सत्त्वे घटस्य प्रकृतिः सत्त्वं नास्ति चेत् घटाभावस्य उत्पादविनाशशाली चतुर्द्वयम् अभावः सामयिक अभावः तत्त्वसमयानुसारेण इति नैयायिक एकदेशिनः तेषाम् अभिप्रायः। प्राचीनाः किं वदन्ति घटकाले घट अत्यन्ताभाव बुद्धेः मास्तु घटाभाव प्राचीन घटकाले घट अत्यन्ताभाव बुद्धिः मास्तु किन्तु अत्यन्ताभाव विरोधिनः प्रतियोगिनः घटस्य तत्र सत्त्वात् अतः नास्ति। घट उत्पत्तेः प्राक्काले तु प्रागभावे तु अभावः वर्तते खलु अतः तदेव वदति विश्वनाथपञ्चाननः अत्र ध्वंसप्रागभावादिकरणे न अत्यन्ताभावः इति प्राञ्चां मतं प्राचीनः प्राञ्चः वदन्ति इति विश्वनाथपञ्चाननः। यदा श्यामघटः अस्ति पाकदशानन्तरं रक्तघटः भवति। श्यामघटे रक्तघटः वर्तते वा अत्र श्यामघटः अस्ति अन्यः घटः पाकानन्तरं रक्तरूपेण परिवर्तितः तत्र अस्ति श्यामघटः अत्र अस्ति रक्तघटः अस्ति द्वयमपि घटः कुलालेन निर्मितः अत्र आमपाके निक्षिप्तः घटः रक्तरूपम् अस्ति अन्यथा श्यामघटः। यदि अभावः नित्यः इति स्वीकरणीयः वा अत्र श्यामघटे रक्तरूपस्य अभावः स्वीकरणीयः वा किं करणीयः तत्र इत्युक्ते श्यामघटे रक्तः नास्ति रक्तघटे श्यामः नास्ति बुद्धिः प्रागभावं ध्वंसं च अवगाहते न तु तत् अत्यन्ताभावं तयोः विरोधि। यदि श्यामघटे वयं वक्तुं शक्नुमः श्यामघटे रक्तवर्णस्य प्रागभावः इदानीमपि नास्ति अथवा रक्तवर्णस्य ध्वंस रक्तघटे श्यामवर्णस्य ध्वंसः इति वक्तुं शक्यते किन्तु अत्र अत्यन्ताभावरूपेण तत्र मास्तु इति तेषां मतिः। यतः कदाचित् प्रतियोगिनः सत्त्वं वर्तते खलु नद्याः किं वदन्ति नद्यास्तु तत्र विरोधे मानाभावः ध्वंसादिकालावच्छेदनापि अत्यन्ताभावः वर्तते एव ध्वंसप्रागभावयोः प्रतियोगी अत्यन्ताभावेन सह विरोधे बाधकप्रमाणं कुत्रापि नास्ति। यस्मिन् काले श्यामघटादौ रक्तादिध्वंसः वर्तते तदा रक्तादि प्रागभावः वर्तते अन्यथा तादृशकालावच्छिन्नविशिष्टेपि घटे रक्त अत्यन्ताभावः वर्तते अत्यन्ताभावस्य प्रतियोगिना सह विरोधः भवति तेषां सिद्धम्। अन्यः अपि अस्ति तत्र अभावस्य अधिकरणात्मकम् अभावस्य अधिकरणं किं भवति अभावस्य भाव अतिरिक्तपदार्थत्वेन प्रमाणत्वाभावात् अभावस्य विभागः एव अनुपपन्नः इति मीमांसकानां प्राभाकराणां मतमस्ति। अभावः अस्माभिरपि तमसः निरूपणे किमुक्तम् आसीत् प्रौढतेजोभावः तमः इति उक्तम्। तदेव द्रव्यत्वाभावः तमत्वाभावः कर्मत्वाभावः अभावस्य भाव अतिरिक्तपदार्थत्वं किम् अतिरिक्तपदार्थत्वरूपेण किमर्थं स्वीकरणीयं तत्र प्रमाणत्वाभावात् अभावस्य विभागः एव मास्तु अनुपपन्नः इति मीमांसकानां प्रभाकराणां विश्वनाथः वदति ननु अस्तु अभावानाम् अधिकरणात्मकत्वं
लाघवात् लाघवात् इत्युक्ते यदि धर्मिः अस्ति अत्र धर्मिणि धर्मकल्पना एव कुर्मः। द्रव्ये द्रव्याभावः, द्रव्ये कर्माभावः, गुणाभावः, ये अभावः इति तत्रैव वदामः चेत् अभावः वदामः चेत् लघुः स्यात्, लाघवं भवति खलु। तदर्थम् अन्यधर्मिणः कल्पना, अतिरिक्तधर्मिणः कल्पना गौरवमेव खलु इति तेषां वादः। तदा चेत् यस्मिन् अधिकरणे भूतलादौ घटः नास्ति इति अभावप्रत्ययः, तस्य अधिकरणत्वे घटाभावत्वकल्पनेन सिद्धिः। एवञ्च क्लुप्तधर्मिणि धर्मकल्पना अक्लुप्तधर्मिणि कल्पनायाः लाघवमेव खलु इति तेषाम् अभिप्रायः। नैयायिकाः किं वदन्ति, अभावस्य अधिकरणत्वस्वरूपे एव गौरवम्। यदि अधिकरणे अभावत्वं यस्यामः तत्रैव गौरवं भवति। यतः घटाभावस्य अधिकरणस्वरूपे भूतले घटाभावः चेत् भूतलस्वरूपः, गृहे घटाभावः चेत् तद् अन्यत् भवति इति भवति, इति सम्भवति। अधिकरणपदार्थत्वे तु यदि अधिकरणेन न स्वीकुर्मः, गृहे अभावः गृहाभावः, गृहे घटाभावः घटाभावः, भूतले घटाभावः भूतलघटाभावः, यावन्ते वर्तन्ते तेषां सर्वेषामपि पृथक् पृथक् करणीयं भवति। तत्र भेदः न सम्भवति। यदि अधिकरणपदार्थे अभावत्वं स्वीकुर्मः, अभावत्वं गृहे वा प्रपञ्चे वा कुत्रावचितपि भवतु, अभावः घटस्य अभावः भवति। अतः अधिकरणपदार्थत्वे तु सर्वेषु अधिकरणेषु एकः एव अभावः आधेयरूपेण अस्माभिः स्वीकर्तव्यः। अभावः आधेयरूपेण एकः अभावः। यदि अधिकरणरूपेण वयं स्वीकुर्मः तदा अभावः आधेयरूपेण सर्वत्र एकः एव इति तेषाम्। एकः एव अभावः आधेयरूपेण तिष्ठति। अभावः किमपि भवतु तत्र एकः एव आधेयरूपेण तिष्ठति। तदेव उक्तं विश्वनाथेन, न अधिकरणात्मकत्वकल्पनापेक्षया अतिरिक्तकल्पनायाः लघीयत्वात् एवञ्च एवं कृते च किं भवति, आधार आधेयभावः उत्पद्यते। एवं क्रमेण आधार आधेयभावः अस्माभिः स्वीकर्तुं शक्यते। अभावस्य अतिरिक्तत्वे यद्वस्तु येन इन्द्रियेण गृह्यते, यदि अतिरिक्तरूपेण अभावः वयं स्वीकुर्मः, येन इन्द्रियेण यद्वस्तु गृह्यते तेनैव इन्द्रियेण तद्गता जातिः तस्य अभावस्य गृह्यते इति प्रतिज्ञामस्ति खलु। अतः एव अतिरिक्तरूपेण अभावस्य स्वीकरणं भवति। शब्द रस गन्धादि अभावानामपि प्रत्यक्षत्वम् उपपद्यते, तेषामपि अभावः स्वीकर्तुं शक्यते। अन्यथा तत्तदधिकरणानां तत्तद् इन्द्रिय अग्राह्यत्वात् प्रत्यक्षत्वं न भवेत् इति तेषाम् आशयः।